येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। Yes. इदानीम् अस्माकं प्रकरणे वयं ह्यः प्रातःकाले कियत्पर्यन्तं विभाषा अवरस्य इति सूत्रपर्यन्तं वयं दृष्टवन्तः। विभाषा अवरस्य विभाषा अपरस्य इति सूत्रे तस्य वार्तिकम् अनन्तरम् अस्तादि सस्य ज्ञापकपर्यन्तम् अस्तादि च इति सूत्रस्य ज्ञापकपर्यन्तं वयं तत्र प्रतिपादनं कृतवन्तः। इदानीम् अग्रिमं सूत्रमस्ति दक्षिण उत्तराभ्याम् अतसुच् इति अग्रिमं सूत्रं। दक्षिण उत्तराभ्याम् अतसुच् तत्र दक्षिण उत्तराभ्याम् अतसुच् इति द्विपदं सूत्रं। दक्षिण उत्तराभ्याम् अतसुच् इति द्विपदं सूत्रं। दिक्शब्देभ्यः इति सूत्रं कालेषु इति पर्यन्तं दिग्देश कालेषु इति दिग्देशकालवृत्तिभ्याम् इति तत्र अनुवर्तते। तर्हि तत्र तत्पूर्वमेव उक्तमस्ति तस्य अनुवृत्तिः तु सततं चलति। तद्धिताः ज्ञाप्रातिपदिकाद इत्यादि तत्र अनुवर्तते यथा पूर्वम्। तत्र एवमस्ति दक्षिण उत्तर इति शब्दद्वयं वयं पश्यामः। तत्र दिग्देशकालवृत्तिभ्याम् इति दक्षिणतः उत्तरतः इति दत्तमस्ति। तत्र एतस्य आशयः नाम तत्र मनोरमायामपि सूत्रस्य अर्थः तु तथा न दत्तः, परन्तु चिन्ता नास्ति। तत्र सूत्रार्थः एवं भवति। दक्षिणशब्दः तदनन्तरम् उत्तरशब्दः। तस्मात् स्वार्थे कीदृश सप्तमी पंचमी प्रथमान्त दिक् देश कालार्थेषु वर्तमानाभ्यां दक्षिण उत्तर शब्दाभ्यां स्वार्थे अतसुच् प्रत्ययः स्यात् इति सूत्रार्थः भवति। एवं सूत्रार्थः भवति। कथं? सप्तमी पंचमी प्रथमान्त दिग्देश कालार्थेषु वर्तमानाभ्यां दक्षिण उत्तर शब्दाभ्यां स्वार्थे अतसुच् प्रत्ययः स्यात् इत्यर्थः। अतसुच् प्रत्ययः स्यात्। तर्हि तत्र एवमस्ति अतसुच् प्रत्ययः स्यात् इति तत्र अतसुच् प्रत्ययः विधीयते अनेन सूत्रेण। तत्र पश्यामः वयं कथं प्रक्रिया भवति इति। अस्तातेः अपवादः इति उक्तम्। अस्तातेः अपवादः, अस्तादिप्रत्ययस्य अपवादः एषः। रूपाणि वयं जानीमः। दक्षिणतः उत्तरतः इत्यादि रूपाणि भवन्ति। तत्र पश्यामः दक्षिण इति शब्दः, दक्षिणशब्दः किमपि नास्ति। दक्षिणस्यां दिशि, दक्षिणस्याः दिशः, दक्षिणादिक् वा इत्यर्थे दक्षिणशब्दात् अतसुच् प्रत्ययः भवति। अतसुच् प्रत्यये चकारः इत्संज्ञकः, उकारः उच्चारणार्थः। अतस् इति अवशिष्यते। दक्षिण अतस् अकारलोपः। दक्षिणतस् पुनः यथा पूर्वं
तत्र सुप्रत्ययः सुप्रत्ययस्य लोपः भवति लुक् लोपः सकारस्य रुत्वे विसर्गे किं भवति सकारस्य रुत्वे विसर्गे तत्र दक्षिणतः इति रूपं भवति। एवमेव उत्तरतः इति रूपं भवति। उत्तरतः उत्तरस्यां दिशि उत्तरस्याः दिशः अथवा उत्तरादिक् इत्यर्थे तत्र किं भवति उत्तरशब्दात् अतसुच् प्रत्ययः भवति। एवमेवं पूर्वोक्तप्रकारेण उत्तरा अतस् उत्तरतस् उत्तरतः इति रूपं भवति। पर अवर इति शब्दद्वयं तस्मिन् विषये उच्यते विभाषा परावराभ्याम् इति। विभाषा परावराभ्याम् इति अग्रिमं सूत्रम्। विकल्पविधिः अस्ति। पर अवर इति शब्दद्वयम्। पर अवर इति शब्दद्वयात् तत्र अतसुच् इति पूर्वसूत्रात् अतसुच् इति अनुवर्तते। दिक् शब्देभ्यः इति पूर्वकालेषु पर्याप्तम् अनुवृत्तिः अस्ति। तद्धिताः प्रातिपदिकं सर्वं भवति। तत्र अतसुच् प्रत्यय विधायकं सूत्रमेतत्। विधेयांशः अतसुच् प्रत्ययः। तत्र सप्तमी पंचमी प्रथमान्त दिग्देश कालार्थेषु वर्तमानाभ्यां पर अवर शब्दाभ्यां विकल्पेन स्वार्थे अतसुच् प्रत्ययः भवति इति सूत्रार्थः। अतसुच् प्रत्ययः भवति इति सूत्रार्थः। स्वार्थे विकल्पेन भवति अतसुच् प्रत्ययः। अतस् इति भवति। सप्तमी पंचमी प्रथमान्त दिग्देश कालेषु अर्थेषु वर्तमानाभ्यां पर अवर इति शब्दाभ्यां विकल्पेन स्वार्थे किं भवति स्वार्थे अतसुच् प्रत्ययः भवति। अतसुच् प्रत्ययः स्यात् इति सूत्रार्थः। अतसुच् प्रत्ययः स्यात्। तत्र अतसुच् प्रत्ययः भवति चेत् तत्र विकल्पविधिः अस्ति। तेन कारणेन यदि अतसुच् नास्ति तर्हि तत्र अतसुच् अभावपक्षे किं भवति तत्र एतदपि भवितुमर्हति। किं हस्तातिप्रत्ययः अपि भवितुमर्हति। तेन कारणेन रूपद्वयं भवति। एकं तु परतः अवरतः इति रूपं भवति। अतसुच् भवति चेत् अस्ताति भवति चेत् परस्तात् अवरस्तात् इति रूपद्वयं भवति। इति एवं रूपद्वयं तत्र परतः अवरतः इति रूपद्वयम्। तत्र पश्यतु परतः इति परस्तात् इति परतः इति बहिः इत्यर्थे बाहर से इत्याद्यर्थे परस्यां दिशि परस्याः दिशः परावादिक् इति विग्रहवाक्यम्। परस्यां दिशि परस्याः दिशः परावादिक् इत्यर्थे परशब्दात् अतसुच् भवति। तर्हि पूर्वोक्तप्रकारेण प्रक्रिया भवति। तर्हि परतः इति रूपं भवति। परतः इति रूपं भवति। तदनन्तरं पुनः अवरशब्दः तदपि समानार्थे अस्ति। अर्थभेदः नास्ति। पर वा अवर वा तद्वयोः अपि समानार्थः। अवरशब्दात् अतसुच् भवति चेत् अवरतः। उभयत्रापि यदि अतसुच् प्रत्ययः नास्ति चेत् अस्ताति प्रत्ययः भवति। तर्हि परस्तात् अवरस्तात् इति रूपं भवति।
तत्र तावदेव विवरणं कर्तव्यमस्ति। अत्र अग्रिमं सूत्रम् अञ्चेर्लुक् इति अग्रिमं सूत्रम्। अञ्चेर्लुक् इति सूत्रमस्ति। अञ्चेर्लुक् इति सूत्रम्। अञ्चत्यन्तात् अञ्चु धातु, अञ्च धातु, अञ्चेः लुक् इति अस्ति। अञ्चेः लुक् इति सूत्रम्। तत्र अञ्चेः लुक् इत्यत्र दिक्शब्देभ्यः इत्यादि यथा पूर्वम् अनुवर्तते। दिक्शब्देभ्यः तत् सूत्रं सर्वत्र अनुवर्तते इति पूर्वमेव उक्तमस्ति। सर्वेषामपि तत्र अनुवृत्तिः भवति अन्यस्सर्वम्। अस्तादि विषये विशेषविधानं करोति। अत्र अस्तादि इति प्रत्ययस्य सन्दर्भे विशेषविधानार्थम् इदं सूत्रम्। तत्र किं भवति? तत्र अन्य सर्वविषयः समानमस्ति। सप्तमी, पंचमी, तदनन्तरं पुनः सप्तमी पंचमी प्रथमा, दिग्देशकालेषु वर्तमानेषु अञ्च धातु अन्ते वर्तते तादृश दिशावाचक शब्देभ्यः इत्यर्थः। प्राक्, प्रत्यक् इत्यादि उदाहरणानि भवन्ति। ते सर्वे अञ्चु उत्तरपदशब्दाः इति व्यवह्रियन्ते। अञ्चु उत्तरपदशब्दाः, अञ्चु उत्तरपदशब्दाः इति उच्यन्ते। माने अञ्च धातु अन्ते भवति तेषां। तर्हि तादृश तदेव अञ्चत्यन्तादि इति उक्तं। तत्र अञ्चत्यन्तात्, अञ्चत्यन्तात् इत्युक्ते अञ्च धातु यस्य अन्ते भवति। यदा उदाहरणाय प्र इति उपसर्गः ततः अञ्च धातु भूत्वा क्विन् प्रत्ययान्तः शब्दः अस्ति, तत्र प्राक् इति शब्दः। तत्र एवं शब्दाः भवन्ति। तत्र प्राची इत्यादि रूपाणि भवन्ति। प्राची इत्यादि रूपाणि भवन्ति। तर्हि तत्र तादृशरूपाणां विषये अत्र प्रतिपादयति। प्राची, उदीची इत्यादि रूपाणि भवन्ति। तेषां रूपाणां विषये वदति। तद् वस्तुतः अञ्चूत्तरशब्दाः इति ते उच्यन्ते। तर्हि अञ्चत्यन्तात् दिक्शब्दात् अस्तादेः लुक् स्यात्। अर्थात् एतादृश प्राची इत्यादि शब्देभ्यः, प्राची उदीची इत्यादि शब्देभ्यः किं भवति? तत्र तत्परे यथा अस्तादि प्रत्ययः भवति, तस्य अस्तादि प्रत्ययस्य लुक् लोपः भवति। अस्तादि प्रत्ययस्य विधानं तु पूर्वं कृतमस्ति दिग्देशकाल इति सूत्रेण, दिक्शब्देभ्यः इति सूत्रेण तत्र अस्तादि प्रत्ययः भवति। कारण दिशावाचकशब्दाः एते। तर्हि तेभ्यः शब्देभ्यः यः अस्तादि प्रत्ययः भवति, तस्य प्रत्ययस्य लुक् लोपः भवति इति एतस्य सूत्रस्य अर्थः। तत्र अस्तादेः लुक् इति अञ्चेः अस्तादेः लुक्, अञ्चत्यन्तात् दिक्शब्दात् अस्तादेः लुक् स्यात् इति सूत्रार्थः। अञ्चत्यन्तात् दिक्शब्दात् अस्तादेः लुक् स्यात्। सूत्रार्थः तु मनोरमा कौमुद्यामेव दत्तः अस्ति। अञ्चत्यन्तात् दिक्शब्दात् अस्तादेः लुक् स्यात् इति सूत्रार्थः। लुक् तद्धित लुकि इति सूत्रमस्ति। लुक् तद्धित लुकि इति सूत्रेण तत्र किं भवति? लुक् तद्धित लुकि इति कुत्र आगच्छति? स्त्रीप्रत्ययप्रकरणे इति मन्ये।
तत्र लुक् तद्धित लुकि इति कारणेन स्त्री प्रत्ययस्य लुक् लोपः भवति। स्त्री प्रत्ययस्य लुक् लोपः भवति, तदेव लुक् तद्धित लुकि इति भवति। तत्र लुक् लोपः भवति। कस्य लुक् लोपः भवति? स्त्री प्रत्ययस्य लुक् लोपः भवति। तत्र प्रथमाध्यायस्य द्वितीयपादे तत्सूत्रम् आयाति। तत्र तद्धित प्रत्ययस्य लोपः यदा भवति तदा ङीप् प्रत्ययस्यापि लोपः भवति इति तत्र नियमः। लुक् तद्धित लुकि तदेव सूत्रं तत्र दत्तमस्ति। लुक् तद्धित लुकि वयं पठितवन्तः इति मन्ये। लुक् तद्धित लुकि इति सूत्रं वयं पठितवन्तः। अहं स्मरामि तदहं पाठितवान्। 14 एकनिमेषः। तत्र शैक्षिकप्रकरणे तत् सूत्रम् आगतमस्ति। तद्धित लुकि सति उपसर्जन स्त्री प्रत्ययस्य लुक् स्यात् इति सूत्रार्थः। 1408 लुक् तद्धित लुकि इति सूत्रम्। स्त्री प्रत्यय प्रकरणे वा इति मम किञ्चित् संशयः आगतः। तद्धित लुकि सति उपसर्जन स्त्री प्रत्ययस्य लुक् स्यात् इति सूत्रार्थः। तर्हि अत्रापि एतेन सूत्रेण तद्धित लुक् भवति खलु, तद्धित लुक् भवति इति कृत्वा अनेन सूत्रेण अत्रापि किं भवति? लोपः भवति। लुक् लोपः भवति। कस्य? स्त्री प्रत्ययस्य लुक् लोपः भवति। प्रक्रियां पश्यामः। प्राच्याः प्राचीवादिक् इत्यर्थे प्राक् इति शब्दः। प्राच्यां दिशि, प्राच्याः दिशः, प्राचीदिक् इत्यर्थे प्राक् इति शब्दः। प्राची इति भवति। तत्र किं भवति इति पश्यामः। प्राक् इति शब्दः भवति। प्राची इति मूलशब्दः भवति। प्राची क्विन् प्रत्ययान्तः शब्दः। अञ्चु उत्तरपद क्विन् प्रत्ययान्त स्त्रीलिङ्गशब्दः प्राची इति ङीपन्तशब्दः। प्राची इति प्रातिपदिकं भवति। प्राची इति प्रातिपदिकात् अस्ताति प्रत्ययः भवति। प्राची इत्युच्यते अञ्चु उत्तरपद शब्दः। अञ्चु उत्तरपद शब्दः। तर्हि प्राची अस्ताति, अस्ताति प्रत्ययस्य लुक् लोपः, अनन्तरं ङीप् लोपः, तर्हि प्राच् इति भवति। प्राच् अस्तादि लोपः जातः। दिक्शब्देभ्यः इति सूत्रेण अस्तादि प्रत्ययः भवति। तस्य अस्तादि प्रत्ययस्य अनेन सूत्रेण अंचेर्लुक् इति सूत्रेण लुक् लोपः। तदनन्तरं ङीप् प्रत्ययस्य लुक् तद्धित लुकि इति सूत्रेण तस्यापि लोपः। अवशिष्यते प्राच्। प्राच् इति अवशिष्यते। तदनन्तरं तस्य सुप्रत्ययः कुत्वं भवति। एवं कृत्वा कुत्वं भवति, सुप्रत्ययस्य लोपः भवति, कुत्वं भवति चकारस्य स्थाने। एवं प्राक् इति रूपं भवति। प्राक् इति रूपं भवति। उदीची इति शब्दात् उदक् इति शब्दः भवति। उदीची इति शब्दात् उत्तरदिशा इत्यर्थे, उत्तरदिशा इत्यर्थे किं भवति? प्राक् इति प्राची इत्युक्ते पूर्वदिशा। प्राची इति पूर्वदिशा, उदीची इति उत्तरदिशा।
उदीची इति उत्तरदिशा अस्ति। तर्हि पूर्वदिशायाम् इत्यर्थे इदानीं पूर्वम् उक्तम् अस्माभिः तद्दिक् प्राक् इति। उत्तरस्यां दिशि उदीच्याम् अथवा उदीच्याः अथवा उदीची वा इत्यर्थे उदक् इति शब्दः, उदीची इति शब्दः भवति। तत्र किमपि समानमेव अस्ति। उदीची इति शब्दः उदीच इ इति भवति। उदीच इ इति ङीप् अस्ति। उदीची अस्तादिलोपः ङीप्लोपः उदच् इति भवति। उदच् इति भवति चेत् तत्र अन्य सर्वं यथा पूर्वं भवति, कुत्वं भवति, विभक्तिकार्यं भवति, उदक् इति रूपं भवति। एतत् सर्वं एतस्य प्रक्रिया तु हलन्तप्रकरणे तु दत्ता अस्ति। हलन्तप्रकरणे एतत् सर्वम् आगतमस्ति अञ्चूत्तरपदशब्दानां विषये सर्वम्। एवं देशे काले च, देशार्थे कालार्थे च एवमेव भवति। तावदेव एतस्मिन् सूत्रे वक्तव्यमस्ति। उपर्युपरिष्टादिति अग्रिमं सूत्रम्। उपर्युपरिष्टात् इति निपातः अस्ति, निपातनमस्ति अत्र। उपरि उपरिष्टात् इति निपातनमस्ति। उपरि इति शब्दः, उपरिष्टात् इति शब्दः। अस्तादेः विषये ऊर्ध्वशब्दस्य उप आदेशः स्यात् रिल् रिष्टातिलौ च प्रत्ययौ। निपातनमस्ति, तेन कारणेन रिल् रिष्टातिल् इत्यादिकं सर्वं निपातितमस्ति, तदनुवृत्तिः किमपि नास्ति तत्र। शब्दद्वयं निष्पाद्यते। ऊर्ध्वं तत्र किमस्ति, अस्तादेः विषये, अस्तादिविषये, अस्ताद्यर्थे अस्तादेः विषये किं भवति, ऊर्ध्वम् इति शब्दात् ऊर्ध्वायां दिशि वसति, ऊर्ध्वायां दिशि, उपरि, ऊर्ध्वायां दिशि इत्यर्थे ऊर्ध्वशब्दस्य उप इति आदेशः भवति। तदनन्तरं तस्मात् प्रत्ययद्वयं, रिल् इति प्रत्ययः, रिष्टातिल् इति प्रत्ययः। लकारः तु स्वरनिमित्तं लिति इति प्रत्ययः भवति। पश्यतु, उपरि उपरिष्टाद् वा वसति अथवा उपरि उपरिष्टाद् वा आगतः, उपरि उपरिष्टात् रमणीयम् इति त्रिषु अर्थेषु। तत्र सप्तमी, पञ्चमी, प्रथमा इति त्रिषु अर्थेषु तस्य प्रयोगः दत्तः अस्ति। कश्चन उपरि वसति, उपरिष्टाद् वसति, अथवा कश्चन उपरि आगतः, उपरिष्टाद् आगतः, उपरि रमणीयम् अथवा उपरिष्टाद् रमणीयम् इति त्रिषु अर्थेषु भवति। प्रक्रिया इति नास्ति, तथापि वयं पश्यामः ऊर्ध्वशब्दः, ऊर्ध्वशब्दात् किं भवति, ऊर्ध्व इत्यस्य स्थाने उप इति भवति, रि भवति, उपरि इति रूपं भवति। रिष्टातिल् इत्यत्र तत्र लकारस्य इत्संज्ञा भवति, इकारः उच्चारणार्थः, तर्हि उपरिष्टात् रिष्टात् इति अवशिष्यते, रिष्टात्। तर्हि ऊर्ध्व रिष्टात्, ऊर्ध्वशब्दस्य स्थाने उप, उपरिष्टात्, उपरिष्टात् इति रूपं भवति। उपरिष्टात् इति रूपं भवति। एवं तत्र रूपद्वयं भवति। तत्र स्पष्टमस्ति, तत्र किमपि विशेषतया वक्तव्यं नास्ति। अग्रिमं सूत्रं पश्चात्। एषः शब्दः अपि बहु प्रसिद्धः शब्दः। अपरशब्दात् पश्चात् इति शब्दस्य व्युत्पत्ति। अपरस्य पश्चभावः
आतिश्च प्रत्ययः अस्तादेर्विषये तत्रापि निपातनमस्ति दिक्शब्दकाल इत्यादि वर्तते पश्चादिति निपातनं क्रियते तत्र कथम् अपरस्यां दिशि अपरस्याः दिशः अपरा दिक् इत्याद्यर्थेषु अपरशब्दात् पश्चादिति सूत्रेण अपर इत्यस्य स्थाने पश्च इति आदेशः भवति पश्च अनन्तरम् आत् इति प्रत्ययः भवति आति इति प्रत्ययः आति इति इकारः उच्चारणार्थः तेन कारणेन आत् इति भवति अपर आत् यस्य इति च इति अकारलोपः अपर क्षम्यतां पश्च आत् पश्च पश्च इत्यस्य अकारस्य लोपः पश्च आत् पश्चात् इत्यर्थः पश्चात् इति शब्दः भवति पश्चात् इति शब्दः बहु प्रसिद्धः शब्दः अपरार्थं दर्शयति पश्चिमभागः इत्यर्थः अपि अस्ति पाश्चात्य इत्यादि वयं वदामः पश्चात् इति शब्दादेव पाश्चात्य इत्यादि शब्दाः भवन्ति पश्चात् इति शब्दः पश्चात् इति सूत्रानन्तरम् अग्रिमं सूत्रम् उत्तराधर दक्षिणादातिः इति अग्रिमं सूत्रम् उत्तर अधर दक्षिणात् इति शब्दत्रयम् उत्तर शब्दः अधर शब्दः दक्षिणा शब्दः इति शब्दत्रयम् एतेभ्यः शब्देभ्यः एतेभ्यः शब्देभ्यः आति इति प्रत्ययः भवति उत्तराधर दक्षिणाधिः इति आति प्रत्यये इकारः उच्चारणार्थः आति प्रत्यये तत्र आति प्रत्यये इकारः उच्चारणार्थः अस्तातेः अपवादः तर्हि सूत्रार्थः तु स्पष्टः उत्तर अधर दक्षिण एतेभ्यः दिशावाची शब्देभ्यः अस्तात्यर्थे आति प्रत्ययः स्यात् आति इति प्रत्ययः स्यात् उत्तर अधर दक्षिण एभ्यः शब्देभ्यः अस्तात्यर्थे आति प्रत्ययः स्यात् आति प्रत्ययः स्यात् तत्र पश्यामः एवं स्पष्टमस्ति उत्तरस्यां दिशि उत्तरस्याः दिशः उत्तरादिक् वा इत्यर्थे उत्तरशब्दात् आति प्रत्ययः भवति आति इत्यत्र इकारः उच्चारणार्थः इति उक्तम् अवशिष्यते आत् उत्तर आत् अन्त्यवर्णलोपः उत्तर आत् उत्तरात् इति रूपं भवति अव्ययशब्दे एते सर्वे अव्ययशब्दाः उत्तरात् एवं उत्तरात् इति उत्तरभागं दर्शयति दक्षिणात् दक्षिणस्यां दिशि इत्यादि अर्थेषु दक्षिणा शब्दात् आत् भवति चेत् दक्षिणात् इति रूपं भवति अधर शब्दः इति अधरस्यां नीचे अधः अधर शब्दात् अधरस्यां दिशि अधरस्याः दिशः अधरादिक् वा इत्यर्थे अधर शब्दात् आत्
अधरशब्दात् एवं भवति। तेन अधरात् इति रूपं भवति। अधरात् इति रूपसिद्धिः। अधरात् इति रूपम्। तत्र तावदेव अस्ति। अग्रिमं सूत्रमस्ति येन पन्यतरस्याम् अधूरे अपञ्चम्याः इति। येन पन्यतरस्याम् अधूरे तत्र पञ्चमी पञ्चमी निरस्यते, अपञ्चम्याः इति अस्ति। येन अन्यतरस्याम् अधूरे अपञ्चम्याः इति पदच्छेदः। येन अन्यतरस्याम् अधूरे अपञ्चम्याः इति पदच्छेदः। तत्र उत्तरादिभ्यः येन तत्र अनुवृत्तिः अस्ति। उत्तराधर दक्षिणात् इति अनुवृत्तिः अस्ति। दिक्शब्देभ्यः इति अनुवृत्तिः अस्ति। तर्हि उत्तरादिभ्यः उत्तराधर दक्षिण उत्तरादिभ्यः येन वा स्यात् अवध्यवधिमतोः सामीप्ये इति पंचमी विना इति उक्तमस्ति। पंचमी विना अवधि अवधिमत् अवधि अथवा अवधिभूत इत्यर्थः। यः अवधि भवति अथवा अवधिभूत इति पदार्थानां सामीप्ये अवधेः समीपे अवधिभूतस्य समीपे इत्यर्थे पंचम्यन्तशब्दं त्यक्त्वा येनप् प्रत्ययः स्यात्। उत्तर अधर दक्षिण एतेभ्यः त्रिभ्यः शब्देभ्यः येनप् इति प्रत्ययः भवति यत्र अवधि विवक्षा अवधेः सामीप्य विवक्षा भवति। अवधेः सामीप्य विवक्षा नाम किमस्ति? यदा उत्तरेण इत्यादि प्रयोगाः भवन्ति। उत्तरेण दक्षिणेन अधरेण तत्र विवक्षा अस्ति। तत्र अवधि अवधि इति विवक्षा भवति। वैकल्पिकमस्ति। अन्यतरस्याम् इति अस्ति। वैकल्पिकमस्ति, पञ्चम्यर्थे न भवति। तर्हि उत्तरस्यां दिशि पूर्वस्य उत्तरस्यां दिशि अथवा उत्तरादिक् इत्यर्थे तत्र उत्तरेण इति प्रयोगः भवति। उत्तर अधर दक्षिण शब्देभ्यः तत्र किं भवति? अदूरे गम्यमाने ये प्रत्ययः भवति। अदूरता सामीप्यं दर्शयति तत्र। तत्र पश्यामः उत्तरेण इति शब्दः, अधरेण इति शब्दः, दक्षिणेन इति शब्दः। उत्तरेण इति एकं शब्दं पश्यामः। उत्तरस्यां दिशि उत्तरावादिक् इत्यर्थे अवधि सामीप्यं दर्शयति। उत्तरशब्दात् येन मध्ये पकारः इत्संज्ञकः उत्तर एन। उत्तरायेन इति स्थिते अकारलोपे अन्त्यवर्णस्य लोपे उत्तरेण नकारस्य नकारादेशः उत्तरेण इति। एते सर्वे शब्दाः प्रसिद्धाः शब्दाः। वयं सामान्यतः बहुषु सन्दर्भेषु तस्य प्रयोगमपि कुर्मः। उत्तरेण
अधरेण एवमेव दक्षिणेन तत्र उक्तमस्ति पक्षे अर्थात् एतत् तत्र पक्षे अन्य प्रत्ययाः भवन्ति पक्षे यथा स्वं प्रत्ययाः भवन्ति तत्र वैकल्पिकमस्ति यथा प्राप्तं यथा स्वम् इत्युक्ते यथा प्राप्तं प्रत्ययाः भवन्ति इत्यर्थः अर्थात् आतिप्रत्ययः अपि तत्र भवितुम् अर्हति अतः सुच् प्रत्ययः अपि भवितुम् अर्हति सर्वं पूर्वोक्तप्रकारेण भवति तत्र आचार्येषु कश्चन मतभेदः अस्ति इह केचित् उत्तरादीन् अननुवर्त्य दिक्शब्दमात्रात् एनपम् आहुः केषाञ्चन आचार्याणाम् एवमस्ति ते किं कृतवन्तः ते वदन्ति उत्तरादीनाम् अनुवृत्तिः अपेक्षा अनुवृत्ति अपेक्षा नास्ति अत्र केवलं दिक्शब्देभ्यः यदा पूर्व अपर इत्यादि दिक्शब्दाः भवन्ति खलु तेभ्यः येन प्रत्ययः भवति इति केषाञ्चन आचार्याणां मतमस्ति तदेव इह केचित् उत्तरादीन् अननुवर्त्य तस्य अनुवर्तनं विना अनुवर्तनम् अकृत्वा दिक्शब्दमात्रात् केवलं दिग्वाचकशब्दाः पूर्व अपर इत्यादि दिग्वाचकेभ्यः दिक्शब्दमात्रेभ्यः एनपम् आहुः येन प्रत्ययः भवति इति उक्तमस्ति तं पक्षं स्वीकुर्मः चेत् एवम् एतादृशरूपाणि भवन्ति केतानि पूर्वेण अपरेण इत्यादि रूपाणि भवन्ति पूर्व इति दिशावाचकशब्दिक्वाचकशब्दः तदनन्तरम् अपरम् इति दिक्वाचकशब्दः तर्हि तत्र पूर्वेण अनन्तरम् अपरेण इत्यादि पूर्वशब्दात् एनप् प्रत्ययः भवति चेत् पूर्वेण इति रूपं भवति अपरशब्दात् एनप् प्रत्ययः भवति चेत् अपरेण इति रूपं भवति एवं रूपाणि भवन्ति दक्षिणादाच् इति अग्रिमं सूत्रम् दक्षिणादाच् दक्षिणात् आच् इति द्विपदं सूत्रम् दक्षिणात् आच् इति द्विपदं सूत्रम् अस्तातेः विषये इति उक्तम् अस्तातेः विषयः अदूरे इति नानुवर्तते तत्र सूत्रार्थः एवं भवति अस्तादेः विषये इति उक्तं मनोरमाकारः अपि सूत्रार्थविषये किमपि अधिकं न उक्तवान् अस्ति तत्र अस्तादेः विषये एतेन अदूरे इति न अनुवर्तते इति सूचितम् एवं च आच् प्रत्यये उत्तर अधर दक्षिणात् इत्यादि प्रत्यये दक्षिण उत्तराभ्याम् इत्यतः सूचित त्रीणि रूपाणि भवन्ति इति तत्र उक्तमस्ति तावदेव आचार्यस्य विवरणं तर्हि सूत्रार्थः एवं भवति सूत्रार्थः तु पञ्चम्यन्त पञ्चमी निर्गता भवति पञ्चमी विहाय पञ्चम्यन्त शब्दान् विहाय सप्तमी प्रथमान्त दिशावाचक दक्षिण शब्दात् अस्तादि अर्थे आच् प्रत्ययः स्यात् सूत्रार्थः भवति पञ्चमी न भवति कारण अपञ्चम्याः इत्येव इति तत्र अस्ति पञ्चम्यन्त व्यतिरिक्त अथवा सप्तमी प्रथमान्त दिशावाची शब्देभ्यः
दिशावाची दक्षिण शब्दात् सप्तमी प्रथमांत दिशावाची दक्षिण शब्दात् अस्ताति अर्थे अस्तातेः विषये आच् प्रत्ययः स्यात्। आच् प्रत्ययः स्यात् इति सूत्रार्थः भवति। आच् प्रत्ययः भवति। तत्र पश्यामः, यदा पश्यतु तत्र दक्षिणा इति रूपं भवति। दक्षिणा वसति, दक्षिणस्यां दिशि वसति इत्यर्थे दक्षिणा वसति, दक्षिणा वसति इति प्रयोगः भवति। एते सर्वे विशिष्टप्रयोगाः भवन्ति। तत्र अन्ये सर्व अतसुच् इत्यादिकं भवन्तः जानन्ति दक्षिणतः इति प्रयोगः। दक्षिणशब्दात् आच्, दक्षिणशब्दात् आच् इति प्रत्ययः भवति। चकारः चकारः इत्संज्ञकः, इत्संज्ञालोपः। दक्षिणा दक्षिणा रमणीयम् इत्यपि रूपं कर्तुं शक्यते, कारण दक्षिणा दिक् इत्यर्थे। प्रथमान्ते दक्षिणा रमणीयम्, अत्र दक्षिणा वसति इति अस्ति, दक्षिणस्यां दिशि इति। दक्षिणशब्दात् आ अन्त्यवर्णलोपः यस्य इति च दक्षिण आ दक्षिणा इति रूपं भवति। अन्य सर्वं यथा पूर्वम्। प्रथमान्त एतद् दक्षिणा वसति इति सप्तम्यन्तस्य उदाहरणम् उक्तं। दक्षिणस्यां दिशि इत्यर्थे दक्षिणा वसति। दक्षिणा दिक् इत्यर्थे दक्षिणा रमणीयम् इति भवति। नपुंसकलिङ्गमस्ति दक्षिणा इति, तेन कारणेन अव्ययशब्दः अस्ति, तेन दक्षिणा रमणीयम् इति कथमपि कर्तुं शक्यते। अपञ्चम्याः इति तत्र अस्ति, पञ्चमीं त्यक्त्वा, तेन कारणेन दक्षिणा आगतः इति प्रयोगः न भवति, तत्र तु दक्षिणात् आगतः इत्येव प्रयोगः भवति। तत्र आच् न भवति, तत्र आच् न भवति, दक्षिणात् इत्येव प्रयोगः भवति। तद् पञ्चम्यर्थे आच् न इति दर्शयितुं प्रत्युदाहरणरूपेण तत्र दक्षिणात् आगतः इति तत्र दत्तः अस्ति। आहि च दूरे इति अग्रिमं सूत्रम्। आहि च दूरे, आहि च दूरे, आहि इति प्रत्ययः विधीयते। दक्षिणाहि इति प्रयोगः अस्ति। आहि च दूरे, दक्षिणादाच् सत्यानुवृत्ति। तदनन्तरम् अपञ्चम्याः अन्य सर्वं दिक्शब्देभ्यः इति। आहि च दूरे, तत्र दूरे अर्थे तत्र कुत्र दूरे, दूरे उक्तरूपत्रयेण सह चत्वारि रूपाणि इति भावः। मनोरमाकारः अपि तत्र सूत्रार्थः तु विशिष्य किमपि न दत्तवान्, स्पष्टमस्ति इति कारणेन तत्र किं भवति, सप्तम्यन्त प्रथमान्त अपञ्चम्याः इति अस्ति। अत्रापि सप्तम्यन्त प्रथमान्त दक्षिणा शब्दात् आहि प्रत्ययः स्यात्। आहि प्रत्ययः स्यात्। चकारग्रहणेन आच् प्रत्ययः अपि स्यात्। आहि च दूरे, दूरे वाच्ये, दूरविषये सप्तम्यन्तात् प्रथमान्तात् दक्षिणशब्दात् दूरे वाच्ये आहि प्रत्ययः स्यात्। आहि प्रत्ययः स्यात्। चादाच्, चादाच् चकारग्रहणेन, सूत्रे चकारग्रहणेन आच् प्रत्ययः अपि स्यात्। दक्षिणा शब्दः
किमपि नास्ति दक्षिणाशब्दः आहि इति प्रत्ययः दक्षिणे दूरदक्षिणे इत्यर्थे दक्षिणस्यां दक्षिणा वा इत्यर्थे दक्षिणशब्दात् आहि दक्षिणा आहि यस्यति च इति अकारलोपः दक्षिणाहि आच् भवति चेत् दक्षिणा तत्पूर्वं दृष्टम् अस्माभिः। अत्र आचार्यः किमर्थम् एवं भिन्नभिन्नसूत्राणि कृतवान् इति वस्तुतः संशयः। वस्तुतः सर्वं मिलित्वा एकत्रापि कर्तुं शक्नोति। उत्तराच्छा इति समानविषयः यद् दक्षिणशब्दादि यद्यद् भवति तत्सर्वम् उत्तरशब्दादपि भवति इति उत्तराच्छा इति अग्रिमं सूत्रम्। उत्तराच्छ आच् आहि इति शेषः। तर्हि पश्यतु उत्तरात् उत्तरतः उत्तराहि उत्तरा इति चत्वारि रूपाणि भवन्ति एतेषाम्। उत्तरशब्दादपि एवमेव भवति। उत्तरात् च आहि दूरे आच् अपञ्चम्याः दिक्शब्देभ्यः इत्यादि अनुवृत्ति भवति। आहि दूरे आच् अपञ्चम्याः दिक्शब्देभ्य कालेषु पर्यन्तम्। तत्र उत्तर शब्दात् अपञ्चम्यन्त अथवा सप्तमी प्रथमान्त उत्तर शब्दात् अस्तादि अर्थे आच् तथा आहि प्रत्ययो स्तः। आहि प्रत्ययः स्याताम्। किं किं भवति तत्र सप्तम्यन्त प्रथमान्त उत्तर शब्दात् अस्तादि अर्थे अस्तादिर् विषये आच् आहि प्रत्ययौ स्याताम् इति सूत्रार्थः। सूत्रार्थः एवमस्ति। सप्तम्यन्त पंचम सप्तम्यन्त प्रथमान्त उत्तर शब्दात् अस्तादिर् विषये आच् आहि प्रत्ययौ स्याताम्। दूरे उत्तर शब्दात् उत्तरस्यां दिशि अथवा उत्तरादिक् दूरे उत्तरादिक् इत्यर्थे दूरे उत्तरस्यां दिशि इत्यर्थे दूरार्थः अस्ति। दूरे उत्तरस्यां दिशि दूरे उत्तरादिक् इत्यर्थे उत्तरा शब्दात् किं भवति उत्तरा शब्दात् आहि प्रत्ययः भवति। आहि उत्तरा आहि यस्यति च इति अकारलोपः उत्तराहि इति रूपं भवति। उत्तराहि तावदेव वक्तव्यमस्ति। आच् प्रत्ययः भवति चेत् उत्तरा इति भवति। आच् प्रत्ययः भवति चेत् उत्तरा इति रूपं भवति। तावदस्ति। संख्यायाः विधार्थे था संख्यायाः विधार्थे था एतस्य सूत्रस्य महत्त्वं नाम वयं पूर्वम् उक्तवन्तः एतावत् पर्यन्तं दिक्शब्देभ्यः इत्यस्य अनुवृत्ति अस्ति। यदा वयं स्मरामः पूर्वं यदा आरम्भं कृतवन्तः तदा एतस्य अनुवृत्तिविषयम् उक्तवान् आसम्। संख्यायाः विधार्थे इति तावत् पर्यन्तम् एतस्य सूत्रस्य संख्यायाः तत्र मनोरमा पश्यतु दिक्शब्देभ्यः इत्यत्र संख्यायाः विधार्थे था इति सूत्रपर्यन्तम् इदं सूत्रम् अस्तातिवर्जम् अनुवर्तते इति अस्ति। तद् एतत् सूत्रमस्ति। संख्यायाः विधार्थे था इति सूत्रम्। क्रियाप्रकारार्थे वर्तमानात् संख्याशब्दात् स्वार्थे था स्यात्। यदा किमपि क्रियाप्रकारं दर्शयति क्रियया सह सम्बन्धः भवति क्रियाप्रकारं तत्र दर्शयति। क्रियाप्रकारं यत्र दर्शयति तत्र
यदा उदाहरणं चतुर्था क्रियते, चतुर्था भुङ्क्ते इति उदाहरणम् अत्र दत्तमस्ति। चतुर्था भुङ्क्ते, चतुर्था, पञ्चथा इत्यादि क्रियाप्रकारं दर्शयति। तत्र यदि कयापि क्रियया सह तस्य सम्बन्धः भवति, आकाङ्क्षा भवति। तादृशसन्दर्भे इति क्रियाप्रकारार्थे चतुर्था भुङ्क्ते इति उदाहरणं दत्तमस्ति अत्र। चतुर्था भुङ्क्ते, चतुर्था भुङ्क्ते इति चतुर्प्रकारं भोजनं करोति इत्यर्थः। पञ्चधा भुङ्क्ते तर्हि पश्यतु, क्रियाप्रकारं दर्शयति। अर्थात् चतुर्था इत्यनन्तरम् एतस्य शब्दानन्तरं किञ्चित् क्रियाप्रकारं दर्शयति चेत् क्रियाप्रकारार्थे वर्तमानात् संज्ञाशब्दात् स्वार्थे धा स्यात्। स्वार्थे धा स्यात्। शब्दः प्रसिद्धः, चतुर्धा, पञ्चधा इत्यादि शब्दाः बहु प्रसिद्धाः शब्दाः सन्ति, वयं जानीमः। वयमपि बहुवारम् एतेषां शब्दानां प्रयोगं कुर्मः। तर्हि पश्यतु, सूत्रार्थः स्पष्टः। क्रियाप्रकारार्थे वर्तमानात् संख्याशब्दात्, संख्यावाचकशब्दात् स्वार्थे किं भवति? चतुर्वारं करोति इत्यर्थे चतुर्धा करोति इत्यर्थः। था स्यात्, था इति प्रत्ययः स्यात्। चतुर्धा इति उदाहरणं। चतुर्शब्दः, चतुर्शब्दात् धा इति प्रत्ययः। चतुर्शब्दः, चतुर्शब्दात् धा इति प्रत्ययः। चतुर्था इति रूपं भवति। चतुर्था, पञ्चथा रूपं भवति। चतुर्था, पञ्चथा, पञ्चन् शब्दः अस्ति चेत् पञ्चथा इति रूपं भवति। पञ्चन् नकारस्य लोपः भवति। पञ्चथा, पञ्चथा। तत्र चतुर्धा, पञ्चधा इत्यादि पञ्चप्रकारत्वं भवति चेत् पञ्चधा इत्यादि प्रयोगः भवति। इतोपि था प्रत्ययः अपरस्मिन् अर्थे अपि अस्ति। तद्दर्शयितुम् अग्रिमं सूत्रम्। अधिकरणविचाले च इति अग्रिमं सूत्रम्। अधिकरणविचाले च, अधिकरणविचाले च इति द्विपदं सूत्रम्। संख्यायाः धा इति अनुवर्तते। तद्धिताः यत् सर्वं पूर्ववत् भवति। द्रव्यस्य संख्यान्तरापादाने संख्यान्तरापादने संख्यायाः धा स्यात्। एकद्रव्यं भवति, पूर्णसमूहः। तस्य समूहस्य विभजनं करोति। तदेव द्रव्यस्य संख्यान्तर अपादने इति तत्र दत्तमस्ति। संख्यान्तर अपादनं नाम तस्य विचालः। विचालः नाम एकस्य वस्तुनः, एकस्य समूहस्य गणशः विभजनं करोति इत्यर्थे विचालः इति शब्दः। यदा एकराशि, एकः समूहः, भवतां गृहे 5 किलो चावल अस्ति, तण्डुलम् अस्ति, तस्य 5 जनेभ्यः देयं तत्। तर्हि एकैक किलो परिमितं पञ्चधा करोति, पञ्चधा करोति। तदेव विचालः इति। विचालः इत्युक्ते अनेक संख्यासु परिवर्तनं। तस्य अधिकरणविचालः इति वदति। पूर्णरूपेण अधिकरणविचालः इति तस्य शब्दस्य अर्थः। अधिकरणविचालः इति उच्यते तस्य। अधिकरणविचालः नाम द्रव्यस्य संख्यान्तर अपादनम्। तर्हि तस्मिन् अर्थे अधिकरणं द्रव्यं, तस्य विचालः विचालनं
संख्यान्तरापादनं संख्यान्तरापादनम् इति संख्यान्तरापादनं च न्यूनसंख्यस्य अधिकसंख्याकरणम् अधिकसंख्यस्य न्यूनसंख्याकरणम् इति स्वयमस्ति। पश्यतु, मनोरमायाम् एतस्मिन् विषये किञ्चित् विवरणमस्ति। अधिकरणं नाम द्रव्यं, तस्य विचालः विचालनं, संख्यान्तरापादनं तदाह द्रव्यस्येति। संख्यान्तरापादनं च कथं भवति? संख्यान्तरापादनं च न्यूनसंख्यस्य अधिकसंख्याकरणमपि भवति, अधिकसंख्यस्य न्यूनसंख्याकरणमपि भवति, उभयतापि भवति, उभयतापि भवितुमर्हति। अर्थात् इदानीम् एकसमूहः तस्य पञ्चधाकरणमपि अधिकरणविचालः भवति। पञ्चसमूहेषु यदस्ति तद् द्वयं करोति चेदपि अधिकरणविचालः भवति, उभयतापि भवति। यदा पञ्चगणेषु यद् वस्तु अस्ति तस्य गणद्वयं करोति मिलित्वा न्यूनं कृतम्, अधिकसंख्यस्य न्यूनसंख्याकरणमपि अधिकरणविचालः। न्यूनसंख्यस्य अधिकसंख्याकरणम् एकसमूहः तस्य पञ्चधाकरणमपि अधिकरणविचालः, पञ्चगणस्य द्विधाकरणं वा एककरणं वापि अधिकरणविचालः। एतस्मिन् अर्थेपि धा इति प्रत्ययः संख्यावाचकशब्देभ्यः भवति। यदा उदाहरणाय इदानीं न्यूनसंख्यायाः अधिकसंख्याकरणस्य उदाहरणमस्ति। एकं राशिं पञ्चधा कुरु, एकं राशिं पञ्चधा कुरु इति उदाहरणं। स्पष्टं। तत्र एकसमूहः, एकराशि, राशि इत्युक्ते समूहः, तस्य पञ्चधा कुरु, पञ्चगणेषु तस्य करणं, पञ्चधा विभजनम् इति अर्थे पञ्चधा इति पञ्चन् शब्दात् धा इति प्रत्ययः भवति। पञ्चन् शब्दात् धा इति प्रत्ययः। तर्हि एवमस्ति, पञ्चधा कुरु इति तावदेव अस्ति। पञ्चधा शब्दः पूर्वं कृतः अस्माभिः, केवलम् अर्थं दर्शनीयं, तदर्थमेव एतत् उक्तमस्ति। पञ्चधा कुरु।